गुड़ सम्मिश्रम आमतंडुल संयुतम शर्करादि समायुक्तं नैवेद्यं प्रतिगृह्यताम्। एतानि पृथकान्नानि भगवते श्री सत्यनारायणाय नमः। ओम शर्करा कदलीयुक्तं गोदुग्धेन समन्वितं नैवेद्यं उत्तमं देव गृहान् पुरुषोत्तम इदं सुस्वादु दिव्यान्नं भगवते श्री सत्यनारायणाय नमः। ओम फलानि अमृतकल्पानि स्थापितानि पुरस्तव तेन मे सफला प्राप्तिः भवेद् जन्मनि जन्मनि। एतानि फलादि नैवेद्यानि भगवते श्री सत्यनारायणाय नमः। ओम एतानि नानाविध पक्वान्नानि भगवते श्री सत्यनारायणाय नमः। फिर एतानि मिष्टान्नानि भगवते श्री सत्यनारायणाय नमः। फिर जल्य ओम एतानि ससित दधि चिप्तान्नानि भगवते श्री सत्यनारायणाय नमः। जल्य फिर ओम सर्व पाप हरं दिव्यं गांगेयं निर्मलं जलं दत्तं आचमनीयं ते गृहान् पुरुषोत्तम इदमाचमनीयं भगवते श्री सत्यनारायणाय नमः। फिर जल ओम पूगी फलं महद्दिव्यं नागवल्ली जलेयुतं कर्पूरादि समायुक्तं नैवेद्यं प्रतिगृह्यताम्। इदं ताम्बूलं भगवते श्री सत्यनारायणाय नमः। इदमाचमनीयं ओम भगवते श्री सत्यनारायणाय नमः। इसको ला पाए भगवान के चढ़ा दें। ओम रत्न समन्वितं भूषणार्थं च देवेश गृहान् परमेश्वर इदं भूषणार्थ द्रव्यं भगवते श्री सत्यनारायण। नृसिंहं दैत्यसूदनं ऋषिकेशं जगन्नाथं वागीशं वरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनानन्दं जानकी वल्लभं जयं प्रणमामि सदा सत्य नारायण मतः परं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते विविधापत्सु दुष्टेषु तथा अन्येष्वपि यद्भयं नामान्यतान् संकीर्त्य ईप्सितं फलमाप्नुयात्। सत्यनारायणं देवं वन्देऽहं कामदं प्रभुं लीलया च ततं विश्वं येन तस्मै नमो नमः। एक पुष्पाञ्जलिः। ॐ भगवते श्री सत्यनारायणाय नमः। फिर लिया।